स्वयय्यजस्व स्वयज्ञस्वधावस्वधावस्वयय्यजस्व स्वधाव इति स्वधावः स्वयय्यजस्वयजस्व स्वयज्ञस्वयय्यजस्व तन्वन् तन्वय्यजस्व स्वयज्ञस्वयय्यजस्व तन्वम् यजस्व तन्वन् तन्वय्यजस्व यजस्व तन्वम् वृधानो वृधानस्तन्वय्यजस्व यजस्व तन्वम् वृधानः तन्वम् वृधानो वृधानस्तन्वन् तन्वम् वृधानः वृधान इति वृधानः चक्षुषः पिता पिता चक्षुषश्चक्षुषः पिता मनसा मनसा पिता चक्षुषश्चक्षुषः पिता मनसा पिता मनसा मनसा पिता पिता मनसा हि मनसा पिता पिता मनसा हि मनसा मनसा हि धीरो धीरो हि मनसा मनसा हि धीरः हि धीरो धीरो हि धीरो घृतम् घृतम् धीरो हि धीरो घृतम् धीरो घृतम् घृतम् धीरो धीरो घृतमेने एने घृतम् धीरो धीरो घृतमेने घृतमेने एने घृतम् घृतमेने अजनद जनदेने घृतम् घृतमेने अजनद एने अजनद जनदेने एने अजनन्नमाने नम्नमाने अजनदेने एने अजनन्नम् नमाने एने इत्येने अजनन्नम् नमाने नम् नमाने अजनदजनन्नम् नमाने नम् नमाने इति नम् नमाने यदे यज्जडा यदे दन्ता अन्ता इज्जडा यदे दन्ताः इदन्ता अन्ता इदिदन्ता अदगृहन्ता दगृहन्तान्ता इदिदन्ता अदगृहन्ता अन्ता अदगृहन्ता दगृहन्तान्ता अन्ता अदगृहन्त पूर्वे पूर्वे दगृहन्तान्ता अन्ता अदगृहन्त पूर्वे अदगृहन्त पूर्वे पूर्वे दगृहन्ता दगृहन्त पूर्वादात् पूर्वे दगृहन्ता दगृहन्त पूर्वात् पूर्वादात् पूर्वे पूर्वादिदिदात् पूर्वे पूर्वादित् आदिदिदादादिद्या वा पृथिवी द्या वा पृथिवी इदादादिद्या वा पृथिवी इद्या वा पृथिवी द्या वा पृथिवी इदिद्या वा पृथिवी अप्रथेदामप्रथेदान्द्या वा पृथिवी इदिद्या वा पृथिवी अप्रथेदाम् द्या वा पृथिवी अप्रथेदामप्रथेदान्द्या वा पृथिवी द्या वा पृथिवी अप्रथेदाम् द्या वा पृथिवी इदिद्या वा पृथिवी अप्रथेदामित्यप्रथेदाम् परिद्या वा पृथिवी द्या वा पृथिवी परिपरिद्या वा पृथिवी सद्यः सद्योद्या वा पृथिवी परिपरिद्या वा पृथिवी सद्यः द्या वा पृथिवी सद्यः सद्योद्या वा पृथिवी द्या वा पृथिवी सद्य इत्येत्वा सद्योद्या वा पृथिवी द्या वा पृथिवी सद्य इत्वा द्या वा पृथिवी इदित्या वा पृथिवी सद्य इत्वेत्वा सद्यः सद्य इत्वा परिपरीत्वा सद्यः सद्य इत्वा इत्वा परिपरीत्वेत्वा परिलोकान् लोकान् परीत्वेत्वा परिलोकान् परिलोकान् लोकान् परिपरिलोकान् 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 लोकान् परिपरिलोकान् लोकान् परिदिशो दिशः परिलोकान् लोकान् परिदिशः परिदिशो दिशः परिपरिदिशः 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 दिशः परिपरिदिशो दिशः परिस्वस्वः परिदिशो दिशः परिस्वः परिस्वस्वः परिपरिस्वः सरिदिस्वः ऋतस्य तन्तुम् तन्तुमृतस्य ऋतस्य तन्तुम् विततम् विततम् तन्तुमृतस्य ऋतस्य तन्तुम् विततम्
तन्त्वम् विदधम् विदधम् तन्त्वम् तन्त्वम् विदधम् विसृज्य विसृज्य विदधम् तन्त्वम् तन्त्वम् विदधम् विसृज्य विदधम् विसृज्य विसृज्य विदधम् विदधम् विसृज्य तत्तद्विसृज्य विदधम् विदधम् विसृज्य तत् विदधमिति